ओम साध्यं त्रिवर्ति संयुक्तमहिनायोजितं प्रियं गृहाणमङ्गलं दीपं त्रिलोक्यतिम्रापः भक्त्या दीपं प्रेष्यामि देवाय परमात्मने त्राहि मां नरकाद्घोरादिव्य ज्योतिर्नमोऽस्तुते। ओम मम अग्नेवच्चो वहवे स्वस्तु यन्त्रेन्द्रा सर्वं पुषेम मह्ये यजन्तु मम यानि हव्याकोति सत्या मनसो मे असु ये नो मालिका अङ्गसमज्जनाहं विश्वे देवासिहवेर्यत्वं माहास्महि प्रीतियामा तनो निर्माणतामद्विषते स्वामराजन्न अग्निर्मण्यं व्रतनुदन् अदब्धो गोपाः परिपाहिनस्त्वं प्रत्यञ्चो यन्तु निहितत्वनस्ते मैषा अङ्ग्यत्वं प्रबुधा विनेशतु यजमानं यर्दात् पुरुव्यजानो महिषः शर्मयुगं स दक्षिणो हवे पुरुहूतः पुरुक्षो सनः प्रजायै हव्यस्वं प्रणयेन्द्रमा नूरिरिषो मापरादाः अर्वाञ्चमिन्द्रममुतो हवामहेयो गोजित्तनजितस्वजित्यः यमन्नो यज्ञं विहवेषु सस्वास्य कुर्मो हरिवो मेदिनन्वा आजम्यं केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा आजम्याय स्वाहा आजम्यं केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा आजम्यं केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा आजम्यं केशवाय स्वाहा ओम नारायणाय स्वाहा ओम माधवाय स्वाहा ओम यस्यवानां रूपाभ्यां या देवी सुरमङ्गला त्वया सुन्दरनात् पुंसां सर्वतो जयमङ्गलं लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं धातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते ओम श्री लक्ष्मीनारायणाभ्यै नमः उमामहेश्वराभ्यै नमः वाणीहिरण्यगर्भाभ्यै नमः सजीवर्णराभ्यै नमः अरुन्धतीवष्टाभ्यै नमः मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव श्री सीतारामाभ्यै नमः सर्वेभ्यो महाजनेभ्यो नमो नमः अयं मुहूर्तः शुभमुहूर्तोऽस्तु। आदौ निर्विघ्नपरिसमाप्त्यर्थं श्री महागणाधिपति पूजां करिष्ये। ओम कलशस्य मुखे विष्णुकण्ठे रुद्रसमाश्रिताः
मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा श्रिताः कुक्षौ दशसागरा सर्वे सप्तद्वीपावसुन्दरा अद्वैतो दजर्वेदो सामवेदो अथर्वणः अङ्गैश्च सहिताः सर्वे कलशान्तु समाश्रिताः आपो वायुगं सर्वं विश्वा भूतान्याप प्राणावा आपन्नमापो अमृतमाप सम्राणापो विराणाप स्वराणाप छन्दापुष्यापो ज्योति पुष्यापो युपुष्याप सत्यमाप सर्वा देवता आपो भूर्भुवः स्वरापवम् गंगे जयमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु आयातु श्री महागणाधिपति पूजार्थं दुर्दक्षिकारकाः कलशोदकेन देवमात्मानं पूजा द्रव्याणि च सम्प्रोक्ष्य देवम् आत्मानि च सम्प्रोक्ष्य ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपाद स्वभूमिं विश्वतो वृत्वा अत्यधिष्ठदशाङ्गलं पुरुषे ये वेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्नेनादिरोहति एतावानस्य महिमा अतो ज्याय पुष्यपूरुषः पादोऽस्यः भवात् पुनः ततो विश्वन्यक्रामतो शासनानसने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अश्चरिच्यत पश्चात् भूमिमधोपुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासेदाज्यम् ग्रीष्मेत्मः शरद्दविः सप्तास्यासन् परिदयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अवतनन् पुरुषं वशं तं यज्ञं बर्हिषि प्रोक्षन्नो आपो इष्टाम यो भुवः तानभूतिर्दातना महेरणाय चक्षसे यो वश्यवतमोरसः तस्य बाजे देनः उशतीरिव मातरः तस्मा अरङ्गमावो सख्याय जन्मदा आपो जनयथा जनः श्री महागणाधिपतये नमः फलोदकस्नानं समर्पयामि फलोदकस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि ओम अभिवस्त्रा आसु वसनान्य श्राविदेनो सुदगा पूजमानः अभिचन्द्रावर्तमेनो हिरण्याभ्यस्मानदनो देव सोमा श्री महागणाधिपतये नमः वस्त्रयज्ञं समर्पयामि वनस्पत्युद्भवेद्दिव्यर्णानां गन्धैः संयुतः आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् वनस्पत्युद्भवेद्दिव्यर्णानां गन्धैः संयुतः आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् श्री महागणाधिपतये नमः परिमलभरित धूपमाग्रापयामि स्वाद्यं त्रिवर्ति संयक्तमहिना योजितं प्रियं गृहाणमङ्गलं दीपं त्रैलोक्यतिम्रापः भक्त्या दीपं प्रयच्छामि देवाय परमात्मने त्राहि मां नरकात्कोरा दिव्य ज्योतिर्नमोऽस्तु ते
ओम भूर्भुवस्सुवः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ओद्योतिरसोमं ब्रह्म भूर्भुवस्सुवरोम नारिकेल सहित कदली फल सहित मधुफल निवेदयामि ओम प्राणाय स्वाहा ओम ज्ञानाय स्वाहा ओम समानाय स्वाहा ओम उदानाय स्वाहा ओम ब्रह्मणे स्वाहा मध्ये मध्ये पानीं समर्पयामि अमृताविदानम सूत्रावसं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि ताम्बूलम् पूगे बलेच कर्पूरे नागवल्लीदलैर्युतं मुक्ताद्यूतेन समायुक्तं ताम्बूलं प्रतिगृह्यतां श्री महागणाधिपतये नमः ताम्बूलं समर्पयामि ओम अघोरेभ्यो दघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः सम्राजञ्च विराजञ्च अभिशृण्याचनो गृहे लक्ष्मी राष्ट्रश्रिया मुखे श्रिया माष्टुं श्रियामसि समस्त श्रीरस्तु समस्त मंगलानि भवन्तु नित्य श्रीरस्तु नित्य मंगलानि भवन्तु आनंद कर्पूर नीराजन समर्पयामि हर पार्वती सुते हर महादेव हर ये बोलो गणेश महाराज की जय राजाधिराजाय प्रसह्य स्वाहिने नमो वयं वै श्रवणाय कुर्महे ओम राजाधिराजाय प्रसह्य स्वाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वर वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ओम तद्ब्रह्म ओम तद्वायुः ओम तदात्मा ओम तत्सत्यं ओम तत्सर्वं ओम तत्पुरुर्नमः अंतश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञ स्वं षट्कार स्वमिन्द्र स्वं रुद्र स्वं विष्णु त्वं ब्रह्म त्वं प्रजापतिः त्वं तदाप आपो ज्योतिर्समृतं ब्रह्म भूर्भुवस्सुवरम् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवं कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् सरस्वत्यै च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः श्री महाकाली महालक्ष्मी महासरस्वती समेत श्री वरसिद्धि विनायक देवताभ्यो नमः
వేదోక్త సువర్ణ దివ్య మంత్రపుష్పం సమర్పయామి. అపరాధపూర్వక నమస్కారాన్ని సమర్పయామి. ధ్రువంతే రాజావరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చరాశ్వంధారయితాన్ ధ్రువం ముహూర్తకాలే సూర్యాదీనానాం నవానాం గ్రహాణాం అత్యంతానుకూల్యతా ఫలసిద్ధిరస్తు. He's younger than all of us. చందు సచిన్ బాబు డిఓపి బాబు వసన కుర్చీతో కొడతారంటే రా సరే Okay, hello all. Here's wishing you a very happy Ugadi, and let me introduce you to three girls. Another tells Panapama, and that's Megha Akash. Wish them happy Ugadi. Hi, happy Ugadi. So if you have any questions for me, her, or her, let me know. You'll reply to one question each. I'll probably request them to answer. Okay? I am not seen her in Instagram picture, like, yeah. Even you. Please subscribe. Please do subscribe. Please subscribe. Please subscribe. Please subscribe to our YouTube channel.